सदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द गोपिकाजीवनस्मरणं गोविन्दा गोविन्द गो गो देव देवचतुर्दशात्मकजगत् रूपेण जातः पुनस् तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयम् यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकम् यो भूत्स्फीतरजो विकार विकसन्नानासि सृक्षारसः सोऽयम् विश्वविसर्गदत्तहृदय सम्पश्यमानस्वयम् बोधम् खल्बनवाप्यविश्वविषयम् चिन्ताकुलस्तस्थिवान् तावत् त्वम् जगताम्पते तपतपेत्येवम् हि वैहायसी वाणी नमशिश्रव श्रुतिसुखाम् कुर्वंस्तपः प्रेरणाम् कोऽसौ मामवदत् पुमानिति पूर्णे जगन्मण्डले किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यम् वर्षसहस्रमात्ततपसा तेन त्वमाराधित तस्मै दर्शितवानसि स्वनिलयम् वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्धो बहिष्ट शोकक्रोधविमोहसाध्वसमुखाभावास्तु दूरम् गताः सान्द्रानन्दझरी च यत्र प्रकाशात्मके, तत्ते धाम, विभावितं, विजयते वैकुण्ठरूपम् विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामा वदात द्विषो नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्तथाविधोन्नतपदा दीव्यन्ति तत्ते धामनिरस्तसर्वशमलम् वैकुण्ठरूपम् जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योतिताशान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयम् लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवम् तत्ते पदम् देहि मे प्रतिदर्शिते निजपदे रत्नासनाध्यासितम् भास्वत्कोटिलसत्किरीटकटकाद्याकल्प दीप्राकृति श्रीवत्साङ्कितमात्तकौस्थुभमणि छायारुणम् कारणम् विश्वेषान्तवरूपमैक्षतविदिस्तत्ते विभो भातु मे लाम्भोदकलाय कोमलरुचि चक्रेण च क्रं राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरम् वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा सम्भृतसम्भ्रम कमलभूस्त्व पाद पाथोरुहे हर्षावेशवशं वदो निपतितः प्रीत्या कृतार्थी भवन। ेवमनीषितम् मम विभो ज्ञानम् तदापादय द्वैताद्वैतभवत्स्वरूपपरमेत्याचष्ट तम् त्वाम् भजे आताम्रे चरणे विनम्रमथतम् हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्यगिरम् प्रतोष्य नितराम् तच्चित्तगूढस्वयम् सृष्टौ तम् समुदैरयः स भगवन् उल्लासयोल्लाघता नारायणा ना अखिलगुरो भगवन् ना नमस्ते